अथ तृतीयाध्याये प्रथमः पादः प्रत्ययः परश्च आद्युदात्तश्च अनुदात्तौ सुप्पितौ गुप्तिज्किद्भिः सन् मानबद्धदांशान्भ्यो दीर्घश्चाभ्यासस्य धातोः कर्मणः समानकर्तृकादिच्छायां वा सुप आत्मनः क्यच् काम्यच्च उपमानादाचारे कर्तुः क्यं सलोपश्च भृशादिभ्यो भुव्यच्वेर्लोपश्च हलः लोहितादिदाज्भ्यः क्यश् कष्टाय क्रमणे कर्मणो रोमन्थतपोभ्यां वर्तिचरोः वाष्पोष्मभ्यामुद्वमने शब्दवैरकलहाभ्रकण्वमेघेभ्यः करणे सुखादिभ्यः कर्तृवेदनायाम् नमो वरिवश्चित्रङ्गः क्यच् पुच्छभाण्डचीवराण्णिं मुण्डमिश्रश्लक्ष्णलवणव्रतवस्त्रहलकलकृततुस्तेभ्योऽणिच् धातोरेकाचो हलादेः क्रियासमभिहारे यङ् नित्यं कौटिल्ये गतौ लुपसदचरजपजभदहदशग्रीभ्यो भावगर्हायाम् सत्यापपाशरूपवीणातूलश्लोकसेना लोमत्वच वर्मवर्णचूर्णचूरादिभ्योऽणिच् हेतुमति च कण्ड्वादिभ्यो यक् गुपूधूपविच्छिपणिपनिभ्य आयः ऋतेरीयङ् कमेर्णिङ् आयादय आर्धधातुके वा सनाद्यन्ताधातवः स्यतासि लृलुटोः सिप् बहुलं लेटि कास्प्रत्ययादाम मन्त्रे लिटि इजादेश्च गुरुमतोऽनृच्छः दयायासश्च उषविदजाग्रिभ्योऽन्यतरस्यां भिह्रीभृहुवां श्लुवच्च कृञ्चानुप्रयुज्यते लिटि विदाङ्कुर्वन्त्वित्यन्यतरस्याम् अभ्युत्सादयां प्रजनयां चिकयां रमयामकः पावयां क्रियाद्विदामक्रन्निति छन्दसि च्लि लुङि च्लेहेसिच शल इगुपधादनिटः क्षः श्लिश आलिङ्गने न दृशः णिश्रीदृसृभ्यः कर्तरि चङ् विभाषाध्येष्व्योः गुपेश्छन्दसि नो नयति ध्वनयत्येलयत्यर्दयतिभ्यः अस्यति वक्ति ख्यातिभ्योङ् लिपिसिचि ह्वश्च आत्मनेपदेष्वन्यतरस्यां पूषादिद्युताद्यल्हृदितः परस्मैपदेषु सरति शास्त्यर्तिभ्यश्च इरितो वा ज्रीस्तम्भुमृचुमुलुचुगृचुग्लुचुग्लुञ्चुष्विभ्यश्च क्रीमृद्रिरुहिभ्यश्छन्दसि चिणते पदः दीपजनबुधपूरितायिप्यायिभ्योऽन्यतरस्याम् अचः कर्मकर्तरि दुहश्च न रुधः तपोनुतापे च चिणभावकर्मणोः सार्वधातुके यक् कर्तरिशप् दिवादिभ्यः स्यन् वा भ्राशभ्लाशभ्रमुक्रमुक्लमुत्रसित्रुटिलशः यशोनुपसर्गात् संयसश्च स्वादिभ्यः श्नुः श्रुवः श्रीच अक्षोऽन्यतरस्यां तनूकरणे तक्षः तुदादिभ्यः शः रुधादिभ्यः श्नं तनादिक्रेभ्य उः धिन्विकृण्व्योरच क्रियादिभ्यः श्ना स्तम्भुस्तुम्भुस्कम्भुस्कुम्भुस्कुम्भ्यः श्नुश्च हलः श्नः शानझौ छन्दसि शायजपि व्यत्ययो बहुलं लिङ्ग्याशिष्यं कर्मवत् कर्मणा तुल्यक्रियः तपस्तपः कर्म कस्यैव न दुहस्नु न मां यक् चिणौ कुशिरजोः प्राचां स्यन् परस्मैपदं च धातोः तत्रोपपदं सप्तमीस्थं कृदतिं वासरूपो स्त्रियां कृत्याः तव्यतव्यानीयरः अचोयत् पोरदुपधात् शकिसहोश्च गदमदचरयमश्चानुपसर्गे अवद्यपण्यवर्या गर्ह्यपणितव्यानिरोधेषु वह्यं करणम् अर्यः स्वामिवैश्ययोः
उपसर्या काल्या प्रजने अजर्यं संगतं वदः सुपिक्यप्च भुवो भावे हनस्तच एति स्तुषा स्व्रीद्विजुषः क्यप् हृदुपधाच्चाक्लिपिच्ऋतेः ई च खनः भ्रियो संज्ञायां मृजेर्विभाषा राजसूयसूर्यमृषोद्य रुच्य कुप्य कृष्टपच्याव्यथ्याः भिद्यौ द्यौ नदे पुष्यसिद्ध्यौ नक्षत्रे विपूय विनीय जित्या मुञ्जकल्कहलिषु प्रत्यपिभ्यां ग्रहेः पदास्वैरिबाह्या पक्ष्येषु च विभाषा क्रीवृषोः युग्यं च पत्रे अमावस्यदन्यतरस्यां छन्दसि निष्टर्क्य देवहूय प्रणीयोन्नियोच्छिष्य मर्यस्तर्या ध्वर्य खन्य खान्य देवयज्ञा पृच्छ्य प्रतिशीव्य ब्रह्मवाद्य भाव्य स्ताव्योपचाय प्रीडानि रिहलोर्ण्यत ओरावश्यके आसूयुवपि रपि लपि त्रपि चमश्च आनाय्यो नित्ये प्रणाय्यो सम्मतौ पाय्यसान्नाय्य निकाय्य धाय्या मानहविर्निवास सामिधेनीषु क्रतौ कुण्डपाय्य सञ्चाय्यौ अग्नौ परिचाय्योपचाय्य समूह्याः चित्याग्निचित्ये च नूल्तृचौ नन्दिग्रहीपचादिभ्यो ल्यूणिन्यचः इगुपथज्याप्रीकिरः कः आतश्चोपसर्गे पाघ्राधमाधेट् दृशः शः अनुपसर्गाल्लिम्पविन्दधारि पारिवेद्युदेजि चेति साति साहिभ्यश्च ददाति दधात्योर्विभाषा ज्वलिति कसन्तेभ्योऽणः स्याद्व्यथाश्रुसंस्रवतीर्णवसावह्रीलिहश्लिशश्वसश्च दून्योरनुपसर्गे विभाषाग्रहः गेहे कः शिल्पिनि शून् गस्थकन् ण्युट् च हश्च व्रीहिकालयोः प्रुसृल्वः समभिहारे उन् आशिषि च इति तृतीयाध्याये प्रथमः पादः। अथ तृतीयाध्याये द्वितीयः पादः। कर्मण्यण् ह्वावामश्च आतोऽनुपसर्गे कः सुपिस्थः तुन्दशोकयोः परिमृजापनुदोः प्रेदाज्यः समीख्यः गापोष्टक हरतेरनुद्यमनेच वयसि च आङ्गिताच्छिल्ये अर्हः स्तम्भकर्णयो रमिजपोः शमिधातोः संज्ञायाम् अधिकरणे शेतेः चरेष्टः भिक्षासेनादायेषु च पुरोग्रतोऽग्रेषु सर्तेः पूर्वे कर्तरि क्रियो हेतुताच्छील्यानुलोम्येषु दिवा विभा निशा प्रभा भास्कारान्तानन्तादि बहुनान्दी किं लिपि लिबि बलि भक्ति कर्तृचित्र क्षेत्र संख्या जंघा बाह्व हर्यत् तद्धनुररुषु कर्मणि भृतौ न शब्दश्लोक कलह गाथा वैरचाटु सूत्र मंत्रपदेषु स्तंभशकृतोरिन् हरतेर्धृतिनाथयोः पशौ फले ग्रहिरात्मंभरिश्च छन्दसि वनसनरक्षिमथाम् एजेः खस् नासिकास्तनयोर्ध्माधेटोः नाडीमुष्ट्योश्च उदीकूले रुजिवहोः वहाभ्रे लिहः परिमाणे पचः मितनखे च विध्वरुषोस्तुदः असूर्यललाटयोर्दृशितपोः उग्रं पश्येरम्मदपाणिन्धमाश्च प्रियवशे वदः खज् द्विषत्परयोस्तापेः वाचि यमो व्रते पूः सर्वयोर्दारिसहोः सर्वकूलाभ्रकरिषेषु कषः मेघर्तिभयेषु क्रियः क्षेमप्रियमद्रेण्च आश्रिते भुवः कर्णभावयोः संज्ञायां भ्रीत्रिव्रीजिधारि सहितपिदमः गमश्च अन्तात्यन्ताध्वदूरपार सर्वानन्तेषु डः आशिषि हनः अपेक्लेशतमसोः कुमारशीर्षयोर्णिनिः लक्षणे जायापत्योष्टक
अमनुष्यकर्तृके च शक्तौ हस्तिकपाटयोः पाणिघताडघौ शिल्पिनि आढ्यसुभगस्थूलपलितनग्नान्धप्रियेषु च्व्यर्थेष्वच्वौ क्रियः करणे ख्युन् कर्तरि भुवः खिष्णुच्छुकयौ स्पृशोनुदके क्विन् ऋत्विग्दध्रिक् स्रग्दिगुष्णि गञ्चुयुजि कृञ्चांच त्यदादिषु दृशोनालोचने कैच सत्सु द्विषद्रुह दुह युज विदभिदच्छिदजीनीराजामुपसर्गेऽपि क्विप् भजोण्विः छन्दसि सहः वहश्च कव्यपुरीशपुरीष्येषु यूट् हव्येनन्तः पादं जनसनखनक्रमगमो अविट् अदोन्नन्ने क्रव्ये च दुहः कब्घश्च मंत्रे श्वेतवहोक्थशस्फुरोडाशोण्विन् अवेयजः विजुपे छन्दसि आतो मनिन् क्वनिब्वनिपश्च अन्येभ्योऽपि दृश्यन्ते क्विप् च स्थः क च सुप्यजातौ णिनिस्ताच्छील्ये कर्तर्युपमाने व्रते बहुलमाभीक्ष्ण्ये मनः आत्ममाने खश्च भूते करणे यजः कर्मणि हनः ब्रह्मभ्रूणवृत्रेषु क्विप् बहुलं छन्दसि सुकर्म पापमन्त्रपुण्येषु क्रियः सोमे सूयः अग्नौ चेः कर्मण्यग्न्याख्यायां कर्मणीनि विक्रियः दृशेः क्वनिप् राजनि युधि क्रियः सहे च सप्तम्यां जनेर्डः पञ्चम्यामजातौ उपसर्गे च संज्ञायाम् अनौ कर्मणि अन्येष्वपि दृश्यते निष्ठा सुयजोर्ङ्वनिप् जीर्यते रतृन् छन्दसि लिट् लिटः कानज्वा क्वसुश्च भाषायां सदवसश्रुवः उपेयिवाननाश्वाननूचानश्च लुङ् अनद्यतने लङ् अभिज्यावचने लृट् न यदि विभाषा सा काङ्क्षे परोक्षे लिट् हशश्वतोर्लङ् च प्रश्ने चासन्नकाले लट् स्मे अपरोक्षे च ननौ पृष्ठप्रतिवचने नन्वोर्विभाषा पुरीलुङ् चास्मे वर्तमाने लट् लटः शत्रिशान चावप्रथमासमानाधिकरणे संबोधने च लक्षणहेत्वोः क्रियायाः तौ सत् पुङ्यजोः शानन् ताच्छील्यवयोवचनशक्तिषु चानश् इङ्धार्योः शत्रकृच्छ्रिणि द्विषो मित्रे सोयो यज्ञसंयोगे अर्हः प्रशंसायाम् आक्वेस्तच्छीलतद्धर्मतत्साधुकारिषु त्रिन् अलङ्कृञ् निराकृञ् प्रजनोत्पचोत्पतोन्मदरुच्यपत्रपवृतुवृधुसहचर इष्णुच् णेश्छन्दसि भुवश्च क्लाजिस्थश्च क्स्नुः त्रसि गृधि धृषि क्षिपेः क्नुः शमित्यष्टाभ्यो घिनुण् सम्पृचानुरुधाङ्यमां यस परिसृसंसृज परिदेवि संज्वर परिक्षिप परिरट परिवद परिदह परिमुह दुषद्विष द्रुह दुहयुजा क्रीड विविचत्यजरज भजातिचरापचरामुषाभ्याहनश्च वौकशलसकत्थस्रम्भः अपेचलशः प्रेलपसृद्रुमथवदवसः निन्दहिंसक्लिशखादविनाश परिक्षिप परिरट परिवादिव्याभाषासूयो वुञ् देवी कृशोश्चोपसर्गे चलनशब्दार्थादकर्मकाद्युज् अनुदात्तेत्तश्च हलादेः जुचङ्क्रम्य दन्द्रम्य श्रीगृधिज्वलशुचलशपतपदः क्रुधमण्डार्थेभ्यश्च न यः सुददीपदीक्षश्च लशपतपदस्था भूवृषहनकमगमश्रीभ्य उकै जल्पभिक्षकुट्टलुण्टवृङ्गः शाकन् प्रजोरिणिः जिदृक्षि विश्रीण्वमाव्यथाभ्यमपरिभूप्रसूभ्यश्च स्पृहि गृहि पतिदयि निद्रातन्द्राश्रद्धाभ्य आलुच् दाधेट् सि शदसदोरुः श्रीघस्यदः क्मरच्
भञ्जभासमिदो घुरच विधिभिदिच्छिदेः कुरच इण् नषजि सर्तिभ्यः क्वरप गत्वरश्च जागरूकः यजजपदशां यङः नमि कम्पिस्म्यजसकमहिंसदीपोरः सनाशंस भिक्ष उः विन्दुरिच्छुः क्याच्छन्दसि आद्रिगमहन जनः किकिनौ लिट् च स्वपितृषोर्नजिं श्रीवन्द्योरारुः भियः कृक्लुकनौ स्थेशभासपिसकसो वरच यश्च यङः भ्राजभासधुर्विद्युतोर्जिप्रीजुग्रावस्तुवः क्विप् अन्येभ्योऽपि दृश्यते भुवः संज्ञान्तरयोः विप्रसंभ्यो ड्वसंज्ञायां धः कर्मणिष्ट्रन् दाम्नीशसयुयुजस्तुतुदसिसि च मिह पतदशनहः करणे हलसूकरयोः पुवः अर्तिलुधुसुखनसहचर इत्रः पुवः संज्ञायां कर्तरि चर्षि देवतयोः ङीतः क्तः मतिबुद्धिपूजार्थेभ्यश्च इति तृतीयाध्याये द्वितीयः पादः। अथ तृतीयाध्याये तृतीयः पादः। ऊणादयो बहुलं भूतेऽपि दृश्यन्ते भविष्यति गम्यादयः यावत् पुरानिपातयोर्लट् विभाषा कदा कर्ह्योः किं वृत्ते लिप्सायां लिप्स्यमानसिद्धौ च लोडर्थलक्षणे च लिङ्चोर्ध्वमौहूर्तिके तुमुन्लौ क्रियायां क्रियार्थायां भाववचनाश्च अणकर्मणि च लृट् शेषे च लृटः सद्वा अनद्यतने लुट् पदरुज विषस्पृशो घञ् श्रीस्थिरे भावे अकर्तरि च कारके संज्ञायां परिमाणाख्यायां सर्वेभ्यः इङ्गश्च उपसर्गे रुवः समियुद्रुदुवः श्रीणीभुवोनुपसर्गे वौक्षुश्रुवः अवोदोर्नियः प्रेधृस्तुश्रुवः निरभ्योः पूल्वोः उन्योर्ग्रह क्रीधान्ये यज्ञे समिस्तुवः प्रेस्त्रो यज्ञे प्रथने वावशब्दे छन्दोनाम्नि च उदिग्रहः समिमुष्टौ परिण्योर्नीणोर्द्यूताभ्रेषयोः परावनुपात्यय इणः व्युपयोः शेतेः पर्याये हस्तादाने चेरस्तेये निवासचितिशरीरोपसमाधाने श्वादेश्च कः संघे चानौत्तराधर्ये कर्मव्यतिहारेण च स्त्रियाम् अभिविधौ भाव इनुण् आक्रोशे वन्योर्ग्रहः प्रेलिप्सायां परौ यज्ञे नौव्रीधान्ये उदिश्रयति यौति पूध्रुवः विभाषाङ्गी रूप्लुवोः अवेग्रहो वर्षप्रतिबन्धे प्रेवणिजां रश्मौ च वृणोतेराच्छादने परौ भुवोवज्ञाने एरच ह्रीदोरप ग्रहव्रीद्रिनिश्चिगमश्च उपसर्गे दः नौण च व्यधजपोरनुपसर्गे स्वनः सोर्वा यमः समुपनिविषु च नौ गदनदपठस्वनः क्वणो वीणायां च नित्यं पणः परिमाणे मदोनुपसर्गे प्रमदसम्मदौ हर्षे समुदो रजः पशुषु अक्षेषु ग्लहः प्रजने सर्तेः वः सम्प्रसारणं च नियभ्युपविषु आङ्गी युद्धे निपानमाहावः भावेनुपसर्गस्य हनश्च वधः मूर्तौ घनः अन्तर्घनो देशे अगारैकदेशे प्रघणः प्रघाणश्च उद्घनोत्याधानम् अपघनोऽङ्गं करणे यो विदृशु स्तम्भे कच परौघः उपघ्न आश्रये सङ्घोद्घौ गणप्रशंसयोः निघो निमित्तं द्वितः क्त्रिः ट्वितोऽथुच यजया च यतविच्छ प्रच्छ रक्षोऽनं स्वपोनन् उपसर्गे घोः किः कर्मण्यधिकरणे च स्त्रियां क्तिन् स्थागापापचो भावे मंत्रे वृषेशपचमनविदभूवीरा उदात्तः
ऊति यूति जूति साति हेति कीर्तयश्च व्रजयजोर्भावेक्य संज्ञायां समज निषत निपत मन विद शुइं शीं भ्रीणः क्रियः शच इच्छा अप्रत्ययात् गुरोश्च हलः सिद्धिदादिभ्यों चिन्ति पूजि कथि कुम्भिचर्चश्च आतश्चोपसर्गे ण्या-सश्रन्थो-युज् रोगाख्यायां णुल् बहुलं संज्ञायां विभाषाख्यान परिप्रश्नयोरीञ्च पर्यायार्हणोत्पत्तिषु णुच् आक्रोशे नय्यनिः कृत्य ल्युटो बहुलं नपुंसके भावेक्तः ल्युट् च कर्मणि च येन संस्पर्शात् कर्तुः शरीरसुखं करणाधिकरणयोश्च पुंसि संज्ञायां घः प्रायेण गोचर संचर वह व्रज व्यजापण निगमाश्च अवेत्रिस्त्रोर्घै हलश्च अध्यायन्यायोद्यावसंहाराश्च उदङ्कोनुदके जालमानायः खनो घच ईषद्दुः सुषु कृच्छ्रा कृच्छ्रार्थेषु खल् कर्तृकर्मणोश्च भूक्रियोः आतोयुच् छन्दसि गत्यर्थेभ्यः अन्येभ्योऽपि दृश्यते वर्तमानसामीप्ये वर्तमानवद्वा आशंसायां भूतवच्च क्षिप्रवचने लृट् आशंसावचने लिङ् नानद्यतनवत् क्रियाप्रबन्धसामीप्ययोः भविष्यति मर्यादावचने वरस्मिन् कालविभागे चानहोरात्राणां परस्मिन् विभाषा लिङ्निमित्ते लृङ् क्रियातिपत्तौ भूते च वोताप्योः गर्हायां लडपि जात्वोः विभाषा कथमि लिङ् च किं वृत्ते लिङ् लृटौ अनवक्लृप्त्यमर्षयोरकिं वृत्तेऽपि किङ्किलास्त्यर्थेषु लृट् जातु यदोर्लिङ् यच्च यत्रयोः गर्हायां च चित्रीकरणे च शेषे लृडयदौ उताप्योः समर्थयोर्लिङ् कामप्रवेदने कच्चिति संभावने लमिति चेत् सिद्धाप्रयोगे विभाषा धातौ संभावनवचने यदि हेतुहेतुमतोर्लिङ् इच्छार्थेषु लिङ् लोटौ समानकर्तृकेषु तुमुन् लिङ् च इच्छार्थेभ्यो विभाषा वर्तमाने विधिनिमन्त्रणामन्त्रणाधीष्टसम्प्रश्नप्रार्थनेषु लिङ् लोट् च प्रैषातिसर्गप्राप्तकालेषु कृत्याश्च लिङ् चोर्ध्वमौहूर्तिके स्मे लोट् अधीष्टे च कालसमयवेलासु तुमुन् लिङ् यदि अर्हे कृत्यतृचश्च आवश्यकाधमण्ययोर्णिनिः कृत्याश्च शकी लिङ् च आशिषि लिङ् लोटौ क्तिच्क्तौ च संज्ञायां माङि-लुङ् स्मोत्तरे लङ् च इति तृतीयाध्याये तृतीयः पादः। अथ तृतीयाध्याये चतुर्थः पादः। धातुसम्बन्धे प्रत्ययाः। क्रियासमभिहारे लोट् लोटो ह्यस्वौ वाच तद्ध्वमोः समुच्चयेन्यतरस्यां यथा विध्यनुप्रयोगः पूर्वस्मिन् समुच्चये सामान्यवचनस्य छन्दसि लुङ् लङ् लिटः लिङर्थे लेट् उपसंवादाशङ्कयोश्च तुमर्थे से सेन से सेङ् से कसे नद्यै अध्यैन् कध्यै कध्यैन् शद्यै शध्यैन् तवै तवेङ् तवेनः प्रयै-रोहिष्यै अव्यथिष्यै दृशे विख्ये च शकीणमुल् कमुलौ ईश्वरे तोसुन् कसुनौ कृत्यार्थे तवै केन् केन्यत्वनः अवचक्षे च भावलक्षणे स्थेण् क्री वदि चरि हुतमिजनिभ्यस्तोसुन् श्रीपितृदोः कसुन् अलङ् खल्वोः प्रतिषेधयोः प्राचां क्त्वा उदीचां माङ्गो व्यतिहारे परावरयोगे च समानकर्तृकयोः पूर्वकाले आभीक्ष्ण्ये णमुल् च न यद्यनाकाङ्क्षे विभाषाग्रे प्रथमपूर्वेषु कर्मण्याक्रोशे क्रियः खमुय् स्वादुमि णमुल् अन्यथैवं कथमित्थंसु सिद्धाप्रयोगश्चेत् यथा तथयोरसूया प्रतिवचने कर्मणि दृशिविदोः साकल्ये यावति विन्दजीवोः चर्मोदरयोः पूरेः वर्षप्रमाण उलोपश्चास्यान्यतरस्यां चेलेक्नोपेः निमूलसमूलयोः कषः शुष्कचूर्णरूक्षेषु पिशः समूलाकृतजीवेषु हन् क्री ग्रहः करणे हनः
स्नेहने पिशः हस्ते वर्ति ग्रहोः स्वे पुषः अधिकरणे बन्धः संज्ञायां कर्त्रोजीवपुरुषयोर्नशिवहोः ऊर्ध्वे शुशिपूरोः उपमाने कर्मणि च कषादिषु यथा विध्यनुप्रयोगः उपदंशस्तृतीयायां हिंसार्थानां च समानकर्मकाणां सप्तम्यां चोपपीडरुधकर्षः समासत्तौ प्रमाणे च अपादाने परीप्सायां द्वितीयायां च स्वाङ्गे ध्रुवे परिक्लिश्यमाने च विशिपतिपदी स्कन्दां व्याप्यमाना सेव्यमानयोः अस्यति तृषोः क्रियान्तरे कालेषु नाम्न्यादिशि ग्रहोः अव्यये यथाभिप्रेताख्याने क्रियः क्त्वाणमुलौ तिर्यच्यपवर्गे स्वाङ्गे तस्प्रत्यय कृभुवोः नाधार्थप्रत्ययच्यर्थे तूष्णीमी भुवः अन्वच्यानुलोम्ये शकध्रिषज्याग्लाघटरभलभक्रमसहार्हास्त्यर्थेषु तुमुन् पर्याप्तिवचनेष्वलमर्थेषु कर्तरीकृत भव्यगेयप्रवचनीयोपस्थानीयजन्याप्लाव्यापात्या वा लह कर्मणि च भावे चाकर्मकेभ्यः तयोरेव कृत्यक्तखलर्थाः आदिकर्मणि क्तः कर्तरि च गत्यर्था कर्मक श्लीष शीङ् स्थास वस जन रुह जीर्यतिभ्यश्च दाशगोघ्नौ सम्प्रदाने भीमादयोपादाने ताभ्यामन्यत्रोणादयः क्तोऽधिकरणे च द्रव्यगतिप्रत्यवसानार्थेभ्यः लस्य तिप्तस्झिसिप्तस्थमिभ्वस्मस्तातां झ थासा थां ध्वम् इड् वहि महिं टित आत्मने पदानां टेरे था सहसे लिटस्तझयो रे शिरे च परस्मै पदानां णलतुसुस्थलथुसणल्वमाः विदो लटो वा ब्रुवः पञ्चानामादित आहो ब्रुवः लोटो लङ्वत् ए रुः सेर्ह्यपिच्च वा छन्दसि मेर्निः आमेतः सवाभ्यां वामौ आडुत्तमस्य पिच्च एत ऐ लेटो डाटौ आत ऐ वैतोऽन्यत्र इतश्च लोपः परस्मैपदेषु स उत्तमस्य नित्यं गितः इतश्च तस्थस्थमिपां तान्तं तामः लिङ्गः सीयुट् यासुट् परस्मैपदेषु दात्तो ङिच्च किदाशिषि झस्यरन् इटोत् सुट् तिथोः झेर्जुस् सिजभ्यस्तविधिभ्यश्च आतः लङः शाकटायनस्यैव द्विषश्च तिंशित् सार्वधातुकम् अर्धधातुकं शेषः लिट् च लिङाशिषि छन्दस्युभयथा इति तृतीयाध्याये चतुर्थः पादः।